तादृशेषु गान्धी महात्मनः, सरदार वल्लभाई पटेलः, लाल बहादुर शास्त्री, भगत सिंहः इत्यादि महानुभावाः सन्ति। एकदा स्वातन्त्र्योद्यम समये अलाहाबाद प्रान्ते त्रिवर्ण पताकम् आविष्करणं कर्तुम् उद्यमकाराः प्रयत्नम् अकरोत्। आङ्ग्लेयाः तत्कार्यं निरोधयन्। तत्समये लाल बहादुर शास्त्री स्त्रीवेषं धृत्वा रक्षकभटाः सन्ति चेदपि धैर्येण गत्वा त्रिवर्णपताकम् आविष्कृतवान्। सर्वे आश्चर्यचकिताः अभवन्। त्रिवर्णपताके स्थितानि काषायवर्णः त्यागाय, श्वेतवर्णः शान्तैः, हरितवर्णः सस्यश्यामलैः च सङ्केतः। पताकस्य मध्ये अशोकचक्रे स्थितानि 24 पत्राणि 24 घण्टाः क्रमशिक्षणस्य, धर्मस्य, न्यायस्य च सङ्केतः। स्वातन्त्र्यसमरयोधः, निराडम्बरः, निस्वार्थ राजकीयवेत्ता, त्रिवर्णपताकरूपकर्ता पिङ्गळि वेङ्कय्य आङ्ग्लेयः इति अस्माकं सर्वेषां गर्वकारणम्। भाषाद्वेष निवारणार्थं, संस्कृते परिरक्षणार्थं संस्कृतभाषाध्ययनं कुर्मः। सांस्कृतिक भारतं, समर्थ भारतं कुर्मः। जयतु संस्कृतं, जयतु भारतं। वन्दे मातरं। भारत